पाशुपत शांति स्तोत्रम। ओम नमो भगवते महापाशुपताय अतुलित बलवीर्य पराक्रमाय त्रिपंचनयनाय नानारूपाय नाना प्रहारणोद्यताय सर्वांगरक्ताय भिन्नांजनचय प्रख्याय श्मशान वैताल प्रियाय सर्वविघ्ननिकृन्तनाय सर्वसिद्धिप्रदाय भक्तानुकंपिने असंख्य वक्त्रभुजापादाय तस्मिन् सिद्धाय वैतालवित्रासिने साकिनी क्षोभजनकाय व्याधिनिग्रहकारिणे पापभञ्जनाय सूर्यसोमाग्निनेत्राय विष्णुकवचाय खड्गवज्रस्ताय यमदण्डवरुणपाशाय रुद्रशूलाय ज्वलजिह्वाय सर्वरोगविद्रावणाय ग्रहनिग्रहकारिणे दुष्ट नागक्षयकारिणे ओम कृष्णपिंगलाय फट् हुंकारास्त्राय फट् वज्रहस्ताय फट् शक्तये फट् दंडाय फट् यमाय फट् खड्गाय फट् नैऋत्याय फट् वरुणाय फट् पाशाय फट् ध्वजाय फट् अंकुशाय फट् गदायै फट् कुबेराय फट् त्रिशूलाय फट् मुद्गराय फट् चक्राय फट् पद्माय फट् नागास्त्राय फट् ईशानाय फट् खेटकास्त्राय फट् मुंडास्त्राय फट् कंकालास्त्राय फट् पिच्छिकास्त्राय फट् क्षुरिकास्त्राय फट् ब्रह्मास्त्राय फट् शक्त्यस्त्राय फट् गणास्त्राय फट् पीलीपिच्छास्त्राय फट् गंधर्वास्त्राय फट् मूर्वास्त्राय फट् दक्षिणास्त्राय फट् वामास्त्राय फट् पश्चिमास्त्राय फट् मंत्रास्त्राय फट् साकिन्यस्त्राय फट् योगिन्यस्त्राय फट् दंडास्त्राय फट् महादंडास्त्राय फट् नागास्त्राय फट् शिवास्त्राय फट् ईशानास्त्राय फट् पुरुषास्त्राय फट् अघोरास्त्राय फट् सद्योजातास्त्राय फट् हृदयास्त्राय फट् महास्त्राय फट् गरुडास्त्राय फट् राक्षसास्त्राय फट् दानवास्त्राय फट् क्षौम नरसिंहास्त्राय फट् त्वाष्टास्त्राय फट् सर्वास्त्राय फट् नः फट् वः फट् बः फट् मः फट् श्रीः फट् फेः फट् भूः फट् भुवः फट् स्वः फट् मः फट् जनः फट् तपः फट् सर्वलोक फट् सर्वपाताल फट् सर्वतत्व फट् सर्वप्राण फट् सर्वनाडी फट् सर्वकारण फट् सर्वदेव फट् ह्रीं फट् श्रीं फट् हूं फट् श्रूं फट् स्वां फट् लां फट् वैराग्य फट् मायास्त्राय फट् कामास्त्राय फट् क्षेत्रपालास्त्राय फट् हुंकारास्त्राय फट् भास्करास्त्राय फट् चंद्रास्त्राय फट् विघ्नेश्वरास्त्राय फट् ख्रों ख्रौं फट् रौं रूं फट् भ्रामय भ्रामय फट् छादय छादय फट् उन्मूलय उन्मूलय फट् त्रासय त्रासय फट् संजीवय संजीवय फट् विद्रावय विद्रावय फट् सर्वदुरितं नाशय नाशय